व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अमलानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधेशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः यथा जानन्ति साम्प्रतं महाभाष्यस्य चतुर्थाध्यायस्य प्रथमपादस्य व्याख्यानं प्रचलति। अद्य यत् सूत्रं वर्तते व्याख्यानाय तत् प्रथमं सूत्रम् अवर्तते डाबुभाभ्यामन्यतरस्याम्। एतस्य सूत्रस्य विषये कीदृशः विचारः तावत् काशिकायां वर्तते इति पूर्वं विचार्यते। काशिका ग्रन्थे अत्र ग्रन्थकारः वदति यत् डाप् प्रत्ययः भवति उभाभ्यां मन्नन्तात् प्रातिपदिकात् अनन्ताच्च बहुव्रीहेः अन्यतरस्याम्। अर्थात मन्नन्तात् प्रातिपदिकात् अनन्ताच्च प्रातिपदिकात् विकल्पेन बहुव्रीहेः डाप् प्रत्ययः भवति। एवं क्षम्यतां, तत्र मन्नन्तात् प्रातिपदिकात् अनन्तात् प्रातिपदिकात् बहुव्रीहेश्च विकल्पेन स्त्रीद्वैत्ये डाप् प्रत्ययः भवति इति एतस्य सूत्रस्य तात्पर्यं वर्तते। अत्र काशिकाकारः क्रमशः उदाहरणं प्रस्तौति। मन्नन्तस्य उदाहरणं वर्तते पामन् सीमन् इति शब्दः वर्तते। अत्र पामन् इति शब्दात् स्त्रीत्वविवक्षायाम् अत्र अनेन सूत्रेण डापि सति अनुबन्धलोपे पामन् अ इत्यवस्थायां टिलोपे पाम इति भवति। तेन पामा पामे पामाः एवं रूपाणि भवन्ति। एवं सीमन् शब्दः वर्तते। सीमन् शब्दादपि सीमन् शब्दोऽपि तत्र मन्नन्तः वर्तते। अस्मादपि स्त्रीत्वविवक्षायां तत्र डापि सति सीमा इति रूपं भवति। तो सीमा सीमे सीमाः इति रूपं जायते। किन्तु यदा स्त्रीत्वविवक्षा न भवति तदा न जायते। अथ च पक्षेपि तत्र सीमा सीमानौ सीमानः पामा पामानौ पामानः एवं रूपेण तत्र तेषां स्वरूपं जायते। एवमेव अन्नन्तादपि तथा भवति। अन्नन्ताच्च बहुव्रीहेः, यत्र अन्नन्तः भवति तत्र बहुव्रीहि समासः भवति। यथा अत्र बहवः राजानः यस्यां नगर्यां सा नगरी बहुराजा नगरी इति भवति। अत्र बहुव्रीहि समासः बहुशब्देन राजन शब्दात् बहवः राजानः यस्यां नगर्याम् इति विग्रहे अत्र बहुव्रीहि समासे सति अत्र अन्नन्त शब्दः भवति बहुराजन् इति शब्दः। अत्रापि डापि सति बहुराजा बहुराजे बहुराजाः। एवं बहवः तक्षाणाः यस्यां नगर्यां सा नगरी बहुतक्षा नगरी। तो बहुतक्षा बहुतक्षे बहुतक्षात्रापि डापि सति प्रवर्तते।
पक्षे तावत् बहुराजानः बहुतक्षाणः इत्येव भवति। अत्र प्रश्नः भवति अनत्रस्यां ग्रहणं किमर्थं वर्तते? तदा उच्यते बहुव्रीहौ वनोरच इत्यस्यापि विकल्पः यथा स्यात्। अत्र अनत्रस्यां ग्रहणम् एतदर्थमत्र विहितं वर्तते यत्र बहुव्रीहिसमासः यत्र वर्तते तत्र वनोरच इत्यस्या विकल्पः यथा स्यात्। यथा बहुधी वा बहुधीवरी अत्र भवति। तो अत्र मनोरच इति सूत्रेण नकारस्य रेफे बहुधीवरी इत्येव भवति। तत्र पूर्वं तत्र बहवः धीवानः बहवः पीवानः यस्यां नगर्याम् इति विग्रहे अत्र डावने डापि सति बहुधीवा बहुपीवा इति भवति। बहुधीवन बहुपीवन इत्यवस्थायां वनोरच इति सूत्रस्य प्रवृत्तौ सत्याम् अत्र बहुधीवरी बहुपीवरी इति जायते। एवं विचारः काशिका ग्रन्थे समायातः वर्तते। अत्रैव अत्र विचारः भवति यत् एतस्मिन् विषये भाष्यग्रन्थे कीदृशः विचारः भाष्यदृष्ट्या तावत् विचारयामः। भाष्ये तावत् उच्यते किमर्थम् उभाभ्याम् इत्युच्यते डाप् उभाभ्याम् अन्यतरस्याम् इति सूत्रे। अत्र उभाभ्याम् इत्यस्य कथनस्य किं तात्पर्यम्? उभाभ्याम् योगाभ्याम् डाप् यथा स्यात्। उभाभ्याम् योगाभ्याम् अर्थात मन्नन्तात् प्रातिपदिकात् अन्नन्ताच्च बहुव्रीहेः डाप् प्रत्ययः स्यात्। एतदर्थम् अत्र उभाभ्याम् इति कथितं वर्तते। तत्र कारणम् इत्थमस्ति यत् अत्र एतस्मिन् सूत्रे डाबुभाभ्याम् इत्युक्तं वर्तते। इतः पूर्वं तत्र मनः इति सूत्रं वर्तते, अनो बहुव्रीहे इति सूत्रं वर्तते। मनः इति सूत्रं पृथक्तया मन्नन्तात् अत्र टाप् प्रत्ययं विदधाति। एवं अनो बहुव्रीहे क्षम्यतां तत्र दृष्ट्वा वदामि। एवमस्ति तावत्। हाँ, तो मन्नन्तात् बहुव्रीहे तत्र ङी प्रत्ययस्य निषेधः भवति। एवमेव तत्र अन्नन्तात् बहुव्रीहे तत्र ङी प्रत्ययस्य प्रतिषेधः भवति। तेन सीमा सीमानो सीमानः बहुयज्ञा बहुयज्ञानो बहुयज्ञानः एवं रूपेण अन्नन्त बहुव्रीहे ङीपः निषेधात् अत्र बहुयज्ञा बहुयज्ञानो इति भवति। मनः इति सूत्रेण ङीपः निषेधः सीमा सीमानो इति भवति। अतएव अत्र उभाभ्यां मन्नन्तस्यापि ग्रहणं भवति, अन्नन्त बहुव्रीहि ग्रहणं भवति अनेन सूत्रेण। विकल्पेन एतत् सूत्रं कार्यद्वयं विदधाति, अर्थात् मन्नन्तात् प्रातिपदिकादपि डाप् विदधाति, एवमेव अन्नन्तात् बहुव्रीहे अपि डाप् प्रत्ययं विदधाति, विकल्पेन विदधाति। तेन पक्षे डाप् एव तत्र न ङीप् भवति न डाप् भवति। अतः एवं रूपेण एतस्य रूपं सिद्ध्यति। अतएव अत्र उच्यते उभाभ्यां योगाभ्यां डाप् यथा स्यात् मन्नन्तात् अन्नन्ताच्च बहुव्रीहे। अत्र योग शब्दस्य कथनं कथम् आयाति? उभाभ्यां योगाभ्याम् अत्र योग शब्दस्य उच्चारणं कथं भाष्यकारेण विहितम्? एतस्मिन् विषये कैयटः वदति योगस्था प्रकृतिः योग शब्देन उच्यते। योग शब्देन अत्र
योगस्था प्रकृति अत्र उच्यते अतएव योगाभ्याम प्रकृतिभ्याम उभाभ्याम प्रकृतिभ्याम डाप यथा स्यात् एका प्रकृति तत्र मन्नन्तं प्रातिपदिकम् अपरा च प्रकृति वर्तते अन्नंत बहुव्रीहि संज्ञक संज्ञिका वर्तते। एवं रूपेण अत्र प्रकृतिद्वयस्य अत्र ग्रहणं भवति। भाष्यकारः तस्मिन् विषये कथयति नैतदस्ति प्रयोजनं प्रकृतम् उभयम् अनुवर्तते। अत्र उभाभ्यां ग्रहणस्य किमपि प्रयोजनं न सिद्ध्यति यतो हि मनः इत्यस्मात् मनः इत्यस्य अनुवर्तनं स्यात् अनो बहुव्रीहि इत्यस्मात् अनो बहुव्रीहि इत्यस्य अनुवर्तनं स्यात् तेनैव सिद्धं स्यात्। किमर्थम् अत्र उभाभ्याम् इति ग्रहणम्। अनया रीत्या अत्र उभाभ्याम् इति ग्रहणम् अत्र प्रत्याख्यातं भवति। अधुना प्रत्याख्यान विषये वयं विचारयामः यत् स्वरितेनाधिकारः इति सूत्रेण स्वरितत्व प्रतिज्ञाबलात् अनुवर्तनं भवति। अतः द्वयोः अनुवर्तनम् अत्र प्रतिज्ञाबलात् भवितुमर्हति मनः इत्यस्यापि अनो बहुव्रीहि इत्यस्यापि अनयोः द्वयोः अपि सूत्रयोः अत्र अनुवर्तनं भवितुमर्हेत्। तेन उभाभ्याम् इति कथनस्य आवश्यकता न भवति। अनेन किं स्पष्टं जायते अनेन द्योत्यते उभाभ्याम् इति ग्रहणेन यत् इयं शैली वर्तते सूत्रकारस्य यत् कुत्रापि स्वरितत्व प्रतिज्ञानं नांगीकरोति। सर्वत्र स्वरितत्व प्रतिज्ञानं भवत्वेव एवं न क्वचित् नापि भवति। उभाभ्याम् इति ग्रहणेन ज्ञायते। तेन उभाभ्याम् इति पदस्याभावे मनः इत्यस्य अनो बहुव्रीहि इत्यस्य ग्रहणं न भवितुमर्हति इति कृत्वा उभाभ्याम् इति ग्रहणं सार्थकं भवति इति वक्तुं शक्यते। तथापि भाष्यकारः तत्र लाघवप्रदर्शनाय इत्थम् अत्र प्रदर्शितवान् यत् स्वरितत्व प्रतिज्ञाबलादेव उभयोः सूत्रयोः अनुवृत्तौ सत्याम् उभाभ्याम् इति ग्रहणं तत्र तथा तर्कसंगतं नास्ति इति वक्तुं शक्यते। अथ अन्यतरस्यां ग्रहणं किमर्थम् इति विषये विचारः करणीयः भवति। अन्यतरस्यां ग्रहणं किमर्थं क्रियते एतस्य उत्तरं ददाति अन्यतरस्यां डाव् यथा स्यात् अर्थात् विकल्पेन मन्नन्तात् प्रातिपदिकात् बहुसंज्ञकात् अन्नन्तात् प्रातिपदिकात् विकल्पेन डाप प्रत्ययस्य विधानं भवेत् एतदर्थम् अत्र अन्यतरस्यां ग्रहणे इति कृतं वर्तते। डापामुक्ते प्रतिषेधोऽपि यथा स्यात् यदा डाप प्रत्ययः न भवति तर्हि यत् प्रातिपदिकं मन्नन्तं वर्तते तत्र ऋण्येभ्यो ङीप् इति सूत्रेण प्राप्तः यः ङीप् प्रत्ययः सः निषिध्यते तावत् मनः इति सूत्रेण यच्च प्रातिपदिकं बहुव्रीहि संज्ञकम् अनन्तं वर्तते तस्मात् तत्र प्राप्तस्य ङीपः प्रतिषेधः अनो बहुव्रीहेः इति सूत्रेण भवति। स्माद्धेतोः अत्र डापा मुक्ते प्रतिषेधेऽपि यथा स्यात् इति कथनस्य आशयः सिद्ध्यति भाष्यकारस्य। अग्रे तावत् भाष्यकारः तस्मिन् विषये कथयति नैतदस्ति प्रयोजनम्। यह डाप उच्यते प्रतिषेधोऽपि तौ उभौ अपि वचनात् भविष्यतः अर्थात डाप प्रत्ययोऽपि भवति प्रतिषेधोऽपि भवति। डाप प्रत्ययस्य विधानं डावुहाभ्याम् अन्यतरस्याम् इति सूत्रेण क्रियते। प्रतिषेधः मन्नन्तात् मनः इति सूत्रेण
अनो बहुव्रीहि इति अन्नन्तात् बहुव्रीहि संज्ञकात् तत्र प्रतिषेधः भवति। यदा उभयोः तत्र विधानं भवति तर्हि पर्यायेणैव स्यात्। एकदा तत्र डाप् स्यात्, एकदा मनः इति अनो बहुव्रीहि इति निषेधोऽपि स्यात्। फलतः अत्र द्वयोः रूपयोः सिद्धिः स्यात्। किमर्थम् अन्यत्रस्यां ग्रहणम् इत्याशयः। एवमेव आशयं प्रस्तौति कैयटः। यदि यत्रैव ङीप् प्रतिषेधः तत्रैव डाप् स्यात् तदा प्रतिषेधम् अविधायैव मनो डाप् इत्युच्येत। ततः अनो बहुव्रीहि इत्यनेनापि डावे विधीयेत। स एव हि ङीपं बाधिष्यते किं प्रतिषेधेन। तस्मात् उभय विधान सामर्थ्यात् उभयं भविष्यति। अनेन तत्र अर्थात् पर्यायेण भविष्यति इत्थम् अत्र विचारः सञ्जातः। तत्रोच्यते इदं तर्हि प्रयोजनं डाप् प्रतिषेधाभ्यां मुक्ते ङीप अपि यथा स्यात्। यदा डाप् विधानं ङीपः प्रतिषेधः, यदा उभयोः प्राप्तिर्न भवति तदा ङीप अपि यथा स्यात्। एतदर्थं वर्तते। उच्यते अत्र सिद्धः अत्र ङीप् अन उपधा लोपनोऽन्यतरस्याम् इति सूत्रेण अत्र ङीप् अपि तत्र सिद्धः वर्तते। अन उपधा लोपिनोऽन्यतरस्याम् इति यत् सूत्रं तत् कथयति अन्नन्तात् बहुव्रीहेः उपधा लोपिनो वा ङीप् स्यात्। तेन बहुराज्ञी बहुराज्ञौ बहुराजा बहुराजानौ एते तत्र प्रयोगाः एव रूपेण तत्र सिद्ध्यन्ति। अत्र विकल्पेन अत्र ङीप् विधानं भवति अनुदालोपनोऽन्तरस्याम् इति सूत्रेण। एतस्मिन् विषये अत्र कैयटः कथयति ननु यत्र तेन न सिद्ध्यति सुपर्वा इत्यादौ तदर्थम् अन्यत्रस्यां ग्रहणं कर्तव्यम् इति प्रश्नः कृतः कैयटेन। तत्समाधानमपि उक्तं तेन नैतदस्ति। यथा अनेन अन्यत्रस्यां ग्रहणेन पक्षे ङीप् अनुज्ञायते तदा अन उपधा लोपिनः इति नियमार्थं भवति। उपधा लोपिनः एव अन्नन्तात् ङीप् भवति, अन्यस्मात् न भवति। ततश्च सुपर्वा इत्यादयः अनुपधा लोपिनः ङीपः न भाव्यम् इत्येव एवं रूपेण तत् समाधानं ददाति। अत्र अपरं विचारं प्रस्तौति अत्र भाष्यकारः अथ तत् अन्यतरस्यां ग्रहणं शक्यम् अकर्तुम्। अर्थात् डाभुवामन्यतरस्याम् इति सूत्रे अन्यतरस्यां ग्रहणं वर्तते तन्न कर्तव्यम्। बाढं शक्यम् अर्थात् कर्तुं शक्यम् इत्यर्थः। कथम् यह डाप् अपि उच्यते प्रतिषेधोऽपि अर्थात् डाप् प्रत्ययस्यापि विधानं कथ्यते एवमेव ङीपः प्रतिषेधोऽपि कथ्यते अथ च ङीप् अपि कथ्यते। अर्थात् मनः इति सूत्रेण अनो बहुव्रीहि इति सूत्रेण निषेधः कथ्यते। डागुहाभ्याम् अन्यतरस्याम् इति सूत्रेण अत्र डाप् कथ्यते। अनुपधा लोपिनोऽन्यतरस्याम् इति सूत्रेण अत्र पुनः ङीप् उच्यते। तत्सर्वं कथं स्यात् तदा उच्यते तत्सर्वं वचनात् भविष्यति। तेन वचनेन तत्सर्वं भविष्यति। अतः अत्र अन्यतरस्यां ग्रहणं करणीयम्। यदा अन्यतरस्याम् इति ग्रहणं क्रियते तदैव एते सर्वे प्रत्ययाः कार्यं च तथा भवितुं शक्नोति। उच्यते अत्र भाष्यकारः एतस्मिन् विषये पुनः अपि आक्षिपति तत्र आक्षेपस्य निरासं विदधाति। नैवं शक्यं विज्ञातुम्। तत्र एवं न वक्तुं शक्यते। कथम् अक्रियमाणे हि तत्र अन्यतरस्यां ग्रहणे अनवकाशः ङीप् डाप् प्रतिषेधौ बाधेत। यदा अन्यतरस्याम् इति ग्रहणं न क्रियते तदा यः ङीप् प्रत्ययः सः अनवकाशः स्यात्।
अनवकाशत्वात् डापः अपि तत्र बाधनं कुर्यात्, प्रतिषेधस्य बाधनं कुर्यात्। एतदर्थम् अत्र अन्यत्र समिति ग्रहणं कृतं वर्तते। डाप् प्रतिषेधौ अनवकाशौ तौ वचनात् भविष्यतः। तथा उच्यते डाप् अपि अनवकाशः वर्तते, प्रतिषेधे अपि अनवकाशः। यदा तौ अनवकाशः तो तौ अपि वचनात् भविष्यतः। किमर्थं तत्र अन्यत्र समिति ग्रहणस्य? तस्मिन् उच्यते सावकाशौ डाप् प्रतिषेधौ। तत्र डाप् अपि सावकाशः, प्रतिषेधो अपि सावकाशः। कुत्र अवकाशः वर्तते? सुपर्वा चारुपर्वा इत्यत्र। डाप् इत्यस्य तत्र प्रयोगः सार्थकः, अथ च चारुपर्व इत्यत्रापि वर्तते। एवं रूपेण अन्यतरस्यां ग्रहणमत्र करणीयम्। अग्रे तावद् विचारः भवति, इदं तु खलु अन्यतरस्यां ग्रहणं शक्यम् अकर्तुम्। अर्थात् अनुपधालोपिनोऽन्यतरस्याम् इति अन्यतरस्यां ग्रहणं तत्र इदं तु खलु अन्यतरस्यां ग्रहणं शक्यम् अकर्तुम्। इदम् अर्थात् अस्मिन् अन्यतरस्यां ग्रहणे क्रियमाणे अनुपधालोपिनोऽन्यतरस्याम् इति नियमार्थं कर्तव्यम्। तदेव इह अकृते अन्यतरस्यां ग्रहणे विध्यर्थं भविष्यति। एतदर्थम् अत्र इदं यत् सूत्रं वर्तते डाभुवाम् अन्यतरस्याम् इति सूत्रे अत्र अन्यतरस्यां ग्रहणं न करणीयम् इत्यर्थः। तस् इति आक्षेपः। तस्मिन् विषये भाष्यकारः समाधानं विददाति यत् इदमपि अवश्यं कर्तव्यम्। अर्थात यदा अनुपधालोपिनो अन्यतरस्याम् इति सूत्रस्थम् अन्यतरस्याम् इति पदं करणीयं भवति, तथैव डाबुभाव अन्यतरस्याम् इति सूत्रेपि अन्यतरस्यां ग्रहणं करणीयम्। एतदर्थम् अत्र क्रियते। इदमपि अवश्यं कर्तव्यं। किं पूर्वं डाप् प्रतिषेधः विमुक्ते गीप रौ अपि यथा स्यात्। गीप् प्रत्यय र मनोरच इति सूत्रेण तत्र र विधानं स्यात्। ऋण्येभ्यो इति गीप् विधानं स्यात्। एतदर्थम् अत्र करणीयम्। र विधाने बहुव्रीहि संख्यानं चोदितं तन्न वक्तव्यं भवति। यदा र विधानं भवति तदा बहुव्रीहेः उपसंख्यानं यत् कथितं भवति तन्न वक्तव्यं भवति इति एतस्य तात्पर्यं भाष्यकारः कथितवान्। एतस्मिन् विषये इदमपि अवश्यं कर्तव्यम् इति प्रतीकमादाय कैयटः कथयति, असतिः अन्यतरस्यां ग्रहणे अनुपधालोपिनोऽन्यतरस्याम् इति सूत्रस्थं यद् अन्यतरस्यां तद्विध्यर्थं स्यात्, नियमार्थं न स्यात्। तस्य प्रकरणान्तरेण गीपः विधानात् वनोरच इत्यनेन ऋण्येभ्यो गीप् इत्येतत् सूत्रीय विधीयमानं गीप् संनियोगेन विधीयमानः रेफः बहुधीवरी इत्यत्र न भवितुमर्हेत्। बहुधीविनी इति स्यात्। सति अत्र अन्यतरस्यां यदा ग्रहणं क्रियते तदा अनवरोधः इति सूत्रं नियमार्थं भविष्यति। तेन विध्यर्थमिति बहुधीविरी इत्यत्र ऋण्येभ्यो गीप् इत्यनेनैव अत्र गीप् भवति। तस्य मनोरचितरेफादेशः भवति। यदि तर्हि अन्यतरस्यां ग्रहणेन पक्षे गीप् अनुज्ञायते तदा मन्नन्तादपि प्राप्नोति। तेन व्यवस्थित विभाषायाः अत्र आश्रयणं क्रियते। तेन व्यवस्थित विभाषा विज्ञानात् अत्र न भवति। अथवा इत्यनेन पुनः कैयटः कथयति, डाबुभाभ्याम् इत्येकः योगः क्रियते ततः अन्यतरस्यां द्वितीयः योगः क्रियते। तत्र अनः बहुव्रीहे इति वर्तते। तत्र अनः बहुव्रीहे इति तस्य अनुवर्तनं भवति अनुबहुव्रीहे इत्यस्य, किन्तु मनः इत्यस्य अनुवर्तनं भवति। एवं रूपेण अपि तत्र तथा व्याख्यानं कर्तुं शक्यते। इत्थम् अत्र अथवेत्यादिनापि कैयटः एतस्य तात्पर्यं कथितवान्। एतस्मिन् विषये अत्र पुनः भाष्यग्रन्थः वर्तते। अथ इह कथं भवितव्यम्। अर्थात् अत्र बहुव्रीहि विषये प्रदर्शनं करोति। यतोहि अन्नन्तः शब्दः यः कश्चन वर्तते, तस्मात् यदा बहुव्रीहि समासः क्रियते, यथा बहवः श्वानः यस्याम् अस्यां रथ्यायां, रथ्या अत्र लघु मार्ग विशेषः उच्यते, यथा हिंदी भाषायां गली इत्युच्यते।
तो बहवः स्वानः अस्याम रथ्यायाम बहवः युवानः अस्याम शालायाम इति यदा बहुव्रीहि भवति तो बहुष्वन् बहुयुवन् इत्यनयोः प्रातिपदिकयोः अन्नन्तत्वात् अत्रापि तथा विधानं भवितुमर्हेत्। तेन अत्र नदृतः भवति किमत्र अत्र नद्यन्तात् बहुव्रीहेः कप् विधीयते तथा अत्रापि कपाभाव्यम् अथ नद्यन्तानां वर्तिपदानां यो ब्रूहि ततः अपि कप् इति तत्र कपा न भविष्यति इति संशयम् आदाय अत्र विचारः वर्तते। उच्यते बहुशूका बहुयूका इति भवितव्यम्। अर्थात बहवः श्वानः यस्यां रथ्यायां बहवः युवानः यस्यां शालायाम् अत्र कप् प्रत्ययस्य सूत्रेण अतः संप्रसारणाधिकार्ये कृते दीर्घे च कृते सति बहुशूका बहुयूका इति रूपं भविष्यतः। का रूप सिद्धि स्यात् डाप टिलोपः संप्रसारण। तो संप्रसारण पूर्व रूपत्वं दैत्यस्यति कप् इति रूप सिद्धि विषय होते अत्र डाप प्रत्ययः टिलोपः भवति संप्रसारणं भवति अनन्तरं पररूपं भवति अनन्तरं नदितस्यति कप् भवति। अर्थात बहुष्वन् बहुयवन् इत्यवस्थायाम् अत्र पूर्वं डाबुहाबेनतरसां सूत्रेण डाप् प्रत्ययः टिलोपश्च जायते तर्हि बहुष्व अ बहुयुव अ इति भवति। पकारस्य यकारस्य संप्रसारणे पररूपे नदितस्यति कप् सति संप्रसारणस्य दीर्घे च कृते सति बहुशूका बहुयूका इति रूपं निष्पद्यते। अत्र हलः इति सूत्रेण संप्रसारणान्तस्य दीर्घत्वं भवति। एवं रूपेण बहुशूका बहुयूका इति प्रयोगद्वयं साधितं भाष्यकारेण। एतस्मिन् विषये अत्र भाष्यकारः समादधाति कपा तावन्न भवितव्यम्। अर्थात कप् प्रत्यय अत्र नदितस्य सूत्रेण न भवितुमर्हति। किं कारणं कथं न भविष्यति उच्यते नद्यन्तानां यो बहुव्रीहिः इत्येवं तद्विज्ञायते। अर्थात नद्यन्तानां यत्र बहुव्रीहिः भवति तदा तत्र कप् भवति न चैष नद्यन्तानां बहुव्रीहिः यतो यत्र नद्यन्ता बहुव्रीहिः नास्ति नद्यन्तानां बहुव्रीहि समासः नास्ति अतः अत्र नदितस्य सूत्रेण कप् प्रत्ययः न भविष्यति। एवं प्रसारणे नापि न भवितव्यम् अर्थात् संप्रसारणमपि यत्र न स्यात्। श्वादीनां प्रसारणे नकारान्त ग्रहणम् अनकारान्त प्रतिषेधार्थम्। श्वादीनां संप्रसारणे तत्र नकारान्त ग्रहणं भवति अनकारान्तस्य तत्र प्रतिषेधः भवति। एवं पररूपत्वेन चापि न भवितव्यम् अतः पररूपं न स्यात्। कथं न स्यात् उच्यते वक्षत्वे तत्संप्रसारण पूर्वत्वे समानांग ग्रहणम् असमानांग ग्रहण प्रतिषेधार्थम्। संप्रसारण पूर्वत्वे तत्र समानांग ग्रहणं करणीयं भवति असमानांगस्य प्रतिषेधार्थं भवति। तस्मात् बहुश्वा बहुयुवा इत्येव रूपं स्यात् बहुशूका बहुयूका इति रूपं न स्यात्। एवं रूपेण अत्र विचारः भाष्यकारस्य डाबुहाबन्यमनतरस्याम् इति सूत्रे भवति। अत्र विचारेण आयाति यत् डाबुहाबन्यतरस्याम् इति सूत्रे उभाभ्याम् इति भगवता भाष्यकारेण प्रत्याख्यातम् अस्ति किन्तु अन्यतरस्याम् इति ग्रहणस्य सार्थकता भाष्यकारेण साधिता। अतः डावन्यतरस्याम् इति सूत्रं भवितव्यम् इति अनेन ज्ञायते। किन्तु यथा अनेन जनेन पूर्वम् उक्तं यत् उभाभ्याम् इति ग्रहणेन सूत्रकारः ज्ञापयति सर्वत्र स्वरितेनाधिकारः इत्यनेन स्वरितत्वप्रतिज्ञानं न विवक्षितं भवति इति कृत्वा उभाभ्याम् इति ग्रहणस्यापि सार्थकता भवितुमर्हति। एवं विचारः एतस्मिन् सूत्रे आयाति। अग्रे तावत् सूत्रं वर्तते अनुपसर्जनात्
इति। अनुत्सर्जनात् इति सूत्रे तत्र काशिकाकारः कथयति अधिकारोऽयम्, एतत् सूत्रम् अधिकारसूत्रं वर्तते। उत्तरसूत्रेषु उपसर्जन प्रतिषेधं करोति, अर्थात अनुपसर्जनात् इत्यस्य कथनात् एतस्मात् सूत्रात् अनन्तरं यानि सूत्राणि सन्ति तत्र अनुसर्जनात् इत्यस्य सम्बन्धः भवति। तेन किं जायते यत् अनुपसर्जनादेव तत्र एते स्त्रीप्रत्ययाः भवन्ति, उपसर्जनात् न भवन्ति। तेन ठिड्ढाण द्वैस इत्यादि सूत्रेभ्यः अत्र अनुपसर्जनादेव अत्र गीपादि प्रत्ययाः भवन्ति, अन्यत्र न भवन्ति एवं रूपेण अत्र प्रतिपादितम्। अग्रे तत्र काशिकाकारः वदति यदितः ऊर्ध्वम् अनुक्रमिष्यामः अनुपसर्जनात् इत्येवं तद्वेदितव्यम्। अर्थात इतः ऊर्ध्वं यानि सूत्राणि सन्ति सर्वत्र अनुपसर्जनात् इति तत्र सम्बध्यते। अनुपसर्जनात् टिदन्तात् अनुपसर्जनात् ढ प्रत्ययान्तात् अनुसर्जात् अण प्रत्ययान्तात् अय प्रत्ययान्तात् एवं रूपेण तत्र भवति। तेन कुरुचरी इत्यत्र मद्रचरी इत्यत्र कुरुषु चरति मद्रेषु चरति इति विग्रहे अत्र चरेष्टा इति सूत्रेण टौ प्रत्ययः भवति। तेन कुरुचरः कुरु मद्रचरः इति भवति। स्त्रीत्ववेक्षां ङीपि सति कुरुचरी मद्रचरी इति भवति। अत्र अनुसर्जनः एव टिदन्तः टित् प्रत्ययान्तः शब्दः गृह्यते। तेन कुरुचरी मद्रचरी इति तु भवति ङी प्रत्ययः, किन्तु बहवः कुरुचराः यस्यां नगर्यां बहवः मद्रचराः यस्यां नगर्यां इति विग्रहे अत्र टिदन्तात् अर्थात तिट प्रत्ययान्तः अत्र कुरुचर शब्दः, सः अन्ते वर्तते बहुकुरुचर शब्दः शब्दे। तेन बहुकुरुचर शब्दः बहुमद्रचर शब्दः यः वर्तते सः उपसर्जनः तत्र टित् प्रत्ययः भवति। टिदन्तः उपसर्जनः भवति, अनुसर्जनः नास्ति इति कृत्वा अत्र ङीप् प्रत्ययः न भवति, किन्तु स्त्रीत्वात् अत्र टाप् प्रत्ययः भवति। जाते इति ङीष् कुक्कुटी शूकरी अत्रापि अनुसर्जनः एव गृह्यते शब्दः। तेन बहु कुक्कुटा बहु शूकरा मधुरा अत्र न भवति। अग्रे तावत् काशिकाकारः वदति कथं पुनः उपसर्जनात् प्रत्यय प्रसंगः, अर्थात उपसर्जनात् अत्र प्रत्यय प्रसंगः कथं भवितुमर्हति। उच्यते तदन्त विधिना, तदन्त विधिना अत्र भवति। ज्ञापितं चैतत् अस्ति अत्र प्रकरणे तदन्त विधिः, अत्र तदन्त विधि भवति। तथा च प्रधानेन तदन्त विधि भवति। कुत्र भवति? प्रधानेन भवति, प्रधानेन भवति। यथा कुंभकारी नगरकारी अत्र अण्णन्त शब्दः कुंभकार शब्दः नगरकार शब्दः। अत्र न च अण् इति कृत् ग्रहणम्, अत्र अण् इत्यनेन कृत् प्रत्ययस्य ग्रहणो न भवति। कृत् प्रत्ययस्य ग्रहणं न भवति इत्यस्य किं तात्पर्यं? केवलं कृत् प्रत्ययस्य ग्रहणो न भवति, अपि तु तद्धितः अपि अण् अस्ति। तद्धित यथा अत्र कर्मण्यण् इत्यत्र अण् प्रत्ययः वर्तते तावत् कृत् प्रत्ययेषु तथैव तद्धित विषयेपि अण् प्रत्ययः वर्तते। तेन प्राग्दिव्यतो अण् इत्यनेन अण् इत्यस्य अधिकारः प्रचलति। तया रीत्या अत्र तद्धितस्यापि अण्णन्तस्य ग्रहणं भवति,
एवं कृदन्तस्यापि अण्डन्तस्य ग्रहणं भवति उभयो ग्रहणं भवति इति अनेन रूपेण अत्र प्रतिपादितं भवति। अत्र भाष्यकारः कथयति अनुपसर्जनात् इति किमर्थम् अनुपसर्जनात् इति यत् पदं वर्तते यत् अधिकारसूत्रं वर्तते एतत् अधिकारसूत्रं किमर्थमस्ति। अत्रापि तयैव प्रयोगाः अत्र उपस्थापिताः ये काशिका ग्रन्थे दृष्टाः। बहु प्रिय कुरुचरा मथुरा बहवः कुरुचरा अस्यां मथुरायाम् इत्येवं रूपेण एवं तत्र अत्र उपसर्जनात् बहुकुरुचर शब्दात् प्रिय कुरुचर शब्दात् अत्र गीप प्रत्ययः टिड्ढाण इत्यनेन न भवति एतदर्थम् अत्र अनुसृजा इति ग्रहणं क्रियते। एतस्य समाधानं वदति नैतदस्ति प्रयोजनं कुरुचर शब्दात् प्रत्ययो विधीयते तत्र कः प्रसंज्ञः यद् बहुकुरुचर शब्दात् स्यात् नैव प्राप्नोति नार्थः प्रतिषेधेन। अर्थात एतत् प्रयोजन बहु तत्र कुरुचर शब्दात् प्रत्ययः विधीयते। अत्र कुरुचर शब्दात् अत्र प्रत्ययः भवति इति कुरुचर शब्दः तत्र टित् प्रत्ययान्तः वर्तते तस्मात् टिड्ढाण इति सूत्रेण अत्र गीपः प्राप्तिः वर्तते। तो कुरुचर शब्दात् प्रत्ययः विधीयते तत्र कः प्रसंगः यद् बहुकुरु शब्दात् स्यात् बहुकुरु कथं भवितुमर्हति तदा उच्यते नैव प्राप्नोति नार्थः प्रत्ययः तस्य प्राप्तिरेव नास्ति। यदि टिड्ढाण इति टित् प्रातिपदिकं गृह्यते तत्र किञ्चित् साक्षात् टित् भवति यथा नदट् चोरट् इति किञ्चित् अवयवटित् द्वारेण भवति यथा अवय हि यत्र टित्वम् अकिञ्चित्करं तत्र समुदायार्थं तद् विज्ञायते। स च अवयवः कदाचित् धातुष्टित् भवति यथा स्तनन्धै इत्यत्र क्वचित् तद्धतः टिट्टुलादि भवति क्वचित् लुडादि अत्र टित् भवति। तो तत्र यम समुदायं यः अवयवः न व्यवचरति तदर्थम् अवयवस्य टित्वम् अनेन अत्र स्वीकर्तुं शक्यते। तेन अत्र कुरुचर शब्दात् तत्र टित्वात् ङीपि सति बहु तत्र कुरुचरि इति शब्दः भवति। अत्र कृद्ग्रहण परिभाषाश्रयणेन नै टिदिति कृतः एव ग्रहणम् इति अनेन सिद्ध्यते। उच्यते बहुकुरु शब्दादपि भवितुमर्हति कथं तदन्त विधिना प्राप्नोति यथा अत्र येन विधिस्तदन्तस्य सूत्रेण तदन्त विधिं विधाय अत्र भवितुमर्हति। अतः उत्तरं पठति अनुपसर्जन ग्रहणम् अनर्थकं प्रातिपदिकेन तदन्त विधि प्रतिषेधात्। अनुसर्ज ग्रहणम् अनर्थकं कथं तत्र प्रातिपदिकेन तदन्त विधि प्रतिषेधात् प्रातिपदिकेन तदन्त विधि न भवति। अनुसर्ज ग्रहणम् अनर्थकं किं कारणं प्रातिपदिकेन तदन्त विधि प्रतिषेधात्। कुत्र भवति तदन्त विधि ग्रहणवर्ता प्रातिपदिकेन तदन्त विधि प्रतिषिध्यते। यत्र ग्रहणवान् प्रातिपदिक भवति तत्र तदन्त विधि न क्रियते। एवं अत्र विचारः सञ्जातः। अग्रेपि अत्र भूयान् विचारः सः विचारः अस्माभिः आगामिनि दिने करिष्यते। अत्र अद्य विरमते। सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारतम्।